श्री संस्कृत मातरम् स्वस्ति श्री शुभकृत नाम संवत्सरस्य कार्तिक शुक्ल चतुर्थ्याः शनिवासरस्य तदनु द्वाविंशत्युत्तर द्विसहस्रतमवर्षस्य अक्टोबर नवविंशतितम दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। संप्रति वार्ताः श्रूयन्ताम् प्रवाचिका अनन्या कनिगल्पुल, वार्ता संपादकः सामल मोहनः। अद्यतन वार्ताः। समुद्रेषु नदीषु जलाशयेषु च प्लास्टिक व्यर्थ पदार्थानां कारणेन जलचराः म्रियन्ते। तस्मात् प्लास्टिक व्यर्थ पदार्थान् संगृह्य निष्कासयितुं इंग्लैंड देशस्य सर्वे विश्वविद्यालयस्य एलियनोर मॉकिंटोश महोदयः 3D गिलबर्ट नामना रोबो मीनमेकं विनिर्मितवान्। एषः रोबो मीनः स्वस्य पृच्छेन चलन् मुखेन व्यर्थ पदार्थान् संगृह्णाति इति। केन्या देशस्य लेक बोलीरिया सरसि ह्यः 3 लक्ष राजहंसाः विहरन्तः आसन्। एतेन सरः पूर्णतया पाटलवर्णयुक्तं भूत्वा आकर्षकम् आसीत्। भारतस्य एका बालिका स्वहस्ताभ्याम् एकवारमेव 15 भावचित्राणि विलिख्य देशे एव विशेषख्यातिं प्राप्तवती। प्रमुखवर्तकः आनंद महेन्द्रा महोदयः ह्यः एतस्याः बालिकायाः चित्रमेकं चटकगुहायां संस्थाप्य विवृतवान् आसीत्। भारतस्य प्रधानी श्रीमान् नरेंद्र मोदी महोदयः ह्यः चिंतन शिविर समावेशे मुख्यातिथि रूपेण भागं गृहीत्वा भाषणं कुर्वन् अस्माकं देशे सर्वत्र आरक्षकाणां समवस्त्रं भवेत्, एतदर्थं राज्य सर्वकाराः विशेष प्रयत्नं कुर्युः इत्येवं सूचितवान् आसीत्। आंध्र प्रदेशस्य मुख्यमंत्री जगन मोहन रेड्डी महोदयः ह्यः वैद्यारोग्य शाखायाः कार्याणां विषये समीक्षां कृत्वा आरोग्यश्री परियोजनायां इतोपि नवाधिक 800 विधाः वैद्यचिकित्साः समायोजितवान्। तेलंगाणायां डिग्री प्रथमार्ध वार्षिक परीक्षाः आगामी फिब्रवरी मासस्य नवम दिनांकात्, पीजी प्रथमार्ध वार्षिक परीक्षाः तृतीयार्ध वार्षिक परीक्षाः च आगामी फिब्रवरी मासस्य 27 दिनांकात् च संचालयितुं राज्यस्य उन्नत विद्या मण्डली ह्यः विश्वविद्यालयान् सूचितवती। इति वार्ताः। अद्यतनं सुभाषितम्। प्राज्ञस्धर्मेण रमते धर्मं चैवोपजीवति, धर्मात्मा भवति ह्येवं चित्तं चास्य प्रसीदति। भावः, अस्मिन् लोके प्राज्ञः धर्मभावनया विहरति, धर्मकार्याणि कुर्वन् जीवति, तस्मात् सः धर्मात्मा नाम्ना सम्पूज्यते, तेन तस्य हृदयम् अपि निर्मलः भवति इति।